अद्य शिक्षक दिवसः अस्ति। अत्र अवसरे देशे विभिन्नाः कार्यक्रमाः आयोज्यन्ते। भारतस्य पूर्वराष्ट्रपतेः विदुषः दार्शनिकस्य भारतरत्नसम्मानेन भूषितस्य च डॉक्टर सर्वपल्ली राधाकृष्णस्य जन्मदिनमालक्ष्य प्रतिवर्षं देशे शिक्षक दिवसः आमान्यते। उत्तरपूर्वे विकासशान्तिभ्यां केन्द्रस्य पुनः एकः महान् पदक्षेपः। गृहमन्त्रिणः अमितशाहस्य उपस्थितौ दिल्ल्यां प्रतिनिधिभिः सहमतिपत्रं हस्ताक्षरैः प्रमाणीकृतम्। गृहमन्त्री एतां सहमतिम् ऐतिहासिकीं वर्णयन् उक्तवान् यत् अद्यतनं दिनम् इतिहासे स्वर्णाक्षरैः अंकितं भविष्यति। राष्ट्रव्यापिनः सूच्यौषधीकरणाभियानस्य अन्तर्गतं देशे अधुनावधि 68 कोटितः अधिकाः जनाः कोविड प्रतिरोधि सूच्यौषधं प्राप्तवन्तः। गतसायं 7 वादनं यावत् 62,25,000 च लाभार्थिनः सूच्यौषधं प्राप्तवन्तः। अफगानिस्ताने गतेभ्यः अनेकेभ्यः दिनेभ्यः तालिबानीयानां नवप्रशासनस्य निर्माणस्य प्रयासः चलति, परमद्य यावत् नवप्रशासनस्य घोषणा नैव जाता। पञ्जशीरे अधुना अपि युद्धं प्रवर्तते। अपरतः अमेरिकीयः विदेशमन्त्री ब्लिंकनः अद्य कतरं गच्छति। टोक्यो पैरालिम्पिक क्रीडास्पर्धासु भारतस्य विजयाभियानं प्रवर्तते। बैडमिण्टन् स्पर्धायां सुहासः स्वर्णपदकाय खेलति। अद्य सायं पैरालिम्पिक क्रीडास्पर्धाः सम्पन्नाः भविष्यन्ति। अवनिलेखरा भारतीयदलस्य ध्वजवाहिका च भविष्यति। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। अद्य शिक्षक दिवसः अस्ति। अत्र अवसरे देशे विभिन्नाः कार्यक्रमाः आयोज्यन्ते। भारतस्य पूर्वराष्ट्रपतेः विदुषः दार्शनिकस्य भारतरत्नसम्मानेन विभूषितस्य च डॉक्टर सर्वपल्ली राधाकृष्णस्य जन्मदिनम् उपलक्ष्य प्रतिवर्षं देशे शिक्षक दिवसः आमान्यते। डॉक्टर सर्वपल्ली राधाकृष्णस्य जन्म 88-अष्टादशशततमे वर्षे सितंबर मासस्य 5 दिनाङ्के तमिलनाडुराज्ये तिरुमणौ अभवत्। अत्र अवसरे विद्यालयेषु, महाविद्यालयेषु, विभिन्नेषु शिक्षणसंस्थानेषु च बहुविधाः कार्यक्रमाः आयोज्यन्ते। ब्रोडो ब्रू NLFT सहमतीनाम् अनन्तरं गतदिने ऐतिहासिकी कार्बी आंग्लांग सहमतिः जाता। उत्तरपूर्वीये दिग्विभागे शान्तिविकासाभ्यां प्रतिबद्धं मोदीशासनं दीर्घकालात् सर्वैः संघटनैः संवादरतम् अस्ति। विभिन्नानां विद्रोहिसंघटनानां प्रायः 1000 जनाः शास्त्राणि परित्यज्य लोकतान्त्रिकीं प्रक्रियां स्वीकृतवन्तः। कार्बी आंग्लांग क्षेत्रसम्बद्धानि 5 संघटनानि अतिरिच्य असमस्य केन्द्रस्य च प्रतिनिधिभिः गृहमन्त्रिणः अमितशाहस्य उपस्थितौ दिल्ल्यां सहमतिपत्रं हस्ताक्षरैः प्रमाणीकृतम्। कार्यक्रमे असमस्य मुख्यमन्त्री हेमंत बिस्वा शर्मा, केन्द्रीयः आयुषमन्त्री सर्बानंद सोनोवालः च उपस्थितौ आस्ताम्। अमितशाहेन उक्तं यत् शासनस्थापनायाः अनन्तरं प्रधानमन्त्री नरेन्द्र मोदी पूर्वोत्तरक्षेत्रस्य सम्पूर्णविकासाय तत्र शान्तिस्थापनायै च पूर्णतः प्रतिबद्धः अस्ति। गृहमन्त्री एतां सहमतिम् ऐतिहासिकीं वर्णयन् उक्तवान् यत् अद्यतनं दिनम् इतिहासे स्वर्णाक्षरैः अंकितं भविष्यति। आज जो हम कार्बी आंग्लोंग एक ऐतिहासिक समझौता जो अभी संपन्न हुआ 4 सितंबर 2021, ये दिन आसाम और कार्बी क्षेत्र के इतिहास में सुवर्णमयी अक्षरों के साथ निश्चित रूप से लिखा जाएगा, क्योंकि आज 5 से अधिक संगठनों के लगभग 1000 कैडर ने हथियार डालकर मेन स्ट्रीम में आने की शुरुआत करी है और असम सरकार और भारत सरकार पूर्णतया कटिबद्ध है।
प्रधानमंत्री नरेंद्र मोदी सर्वकारस्य प्रमुखरूपेण विश्वे अन्यनेतृषु शीर्षस्थाने अस्ति। ग्लोबल डाटा इंटेलिजेंस समवायेन मॉर्निंग कंसल्ट इति एतेन स्वीये ग्लोबल रीडर अप्रूवल अमंग ऑल एडल्ट्स इति नाम्ना प्रकाशिते विवरणे प्रधानमंत्री मोदी शीर्षस्थाने उद्घुष्टः अस्ति। एतदनुसारं श्रीमोदी 70% लोकप्रियतां प्राप्तवान्। एंगला मर्केल एतस्यां सूच्यां 52% लोकप्रियतां प्राप्य चतुर्थे स्थाने अस्ति। संयुक्तराज्यामेरिकीयः राष्ट्रपतिः जो बाइडेन 48% लोकप्रियताम् अवाप्य पंचमे स्थाने, तत्र एव मेक्सिको राष्ट्रपतिः 64% लोकप्रियतया सह द्वितीये स्थाने अस्ति। विश्वस्य नेतृषु प्रधानमन्त्रिणः शीर्षस्थानम् अवलम्ब्य सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः ट्वीट संदेशे लिखितवान्, प्रधानमन्त्रिणः श्री नरेंद्र मोदिनः नेतृत्वे परिष्कारैः सह स्थिरता अपि आगता। समयसीमायां निर्धारितलक्ष्यानि पूर्णानि, पारदर्शिता अथ च वर्धमानेन प्रभावेण सह उत्तरदायित्वम् उदीयमानाय आत्मविश्वासभरिताय भारताय विश्वमञ्चे नेतृत्वेन सह स्वामित्वम् अपि प्रददाति। प्रधानमंत्री नरेंद्र मोदी श्वः सोमवासरे प्रातः 11 वादने दृश्यश्रव्यमाध्यमेन हिमाचलप्रदेशस्य स्वास्थ्यकर्मिभिः कोविड सूच्यौषध प्रदान कार्यक्रमस्य च लाभार्थिभिः सह संवादं करिष्यति। ध्यातव्यम् अस्ति यत् हिमाचलप्रदेशे सूच्यौषधस्य प्रथमा मात्रा सर्वेभ्यः अर्हजनेभ्यः सफलतापूर्वकं प्रदत्ता अस्ति। एतस्य कार्यक्रमस्य अवसरे हिमाचलप्रदेशस्य मुख्यमंत्री अपि उपस्थितः भविष्यति। कोविड-19 महामारीं दृढ़तया सम्मुखीकर्तुं विश्वस्य बृहत्तमं सूच्यौषधीकरणाभियानं भारते प्रवर्तते। राष्ट्रव्यापिनः सूच्यौषधीकरणाभियानस्य अन्तर्गतं देशे अधुनावधि 68 कोटितः अधिकाः जनाः कोविड प्रतिरोधि सूच्यौषधं प्राप्तवन्तः। गतसायं 7 वादनं यावत् 62,25,000 च लाभार्थिनः सूच्यौषधं प्राप्तवन्तः। कोरोनां विरुध्य सूच्यौषधीकरणाभियानं भारते द्रुतगत्या भवति। केन्द्रीयः स्वास्थ्य सचिवः राजेश भूषणः शनिवासरे 11 पूर्वोत्तरपर्वतीयैः राज्यैः केन्द्रशासितप्रदेशैः च सह युगपत् एकस्य उच्चस्तरीयस्य समीक्षोपवेशनस्य अध्यक्षतां कृतवान्। एतानि राज्यानि केन्द्रशासितप्रदेशानि च सन्ति अरुणाचलप्रदेशः, असमः, जम्मूकाश्मीरं, लद्दाखं, मणिपुरं, मेघालयः, मिजोरं, नागालैंडं, सिक्किमं, त्रिपुरा, उत्तराखण्डं च। अत्र उपवेशने राज्यानि सर्वेभ्यः लाभार्थिभ्यः यथायोग्यं सूच्यौषधं प्रदातुम् अनुरुद्धानि सन्ति। देशस्य अनेकेषु राज्येषु अतिवृष्ट्या जलविप्लवेन च स्थितिः गभीरा दृश्यते। बिहारस्य उत्तरप्रदेशस्य अनेके जनपदाः जलविप्लवेन अत्यन्तं प्रभाविताः सन्ति। तत्रैव असमराज्ये जलप्रवाहस्य स्थितिः नियन्त्रणे आगता। एतन्मध्ये जलवायुविभागेन अनेकेषु क्षेत्रेषु वर्षायाः अनुमानं सूचितम् अस्ति। राज्यप्रशासनं च क्षतिग्रस्तेभ्यः क्षेत्रेभ्यः साहाय्योद्धारकार्याणि कुर्वत् अस्ति। गृहमन्त्री अमित शाहः परिवर्तनशीलानि समाह्वानानि प्रति रक्षिबलं भूयः अपि क्षमं भवितुं निवेदितवान्। श्री शाहः रक्ष्यनुसन्धानविकासविभागस्य स्थापना दिवसकार्यक्रमे सहभागं कृतवान्। तेन रक्षिबलम् आन्तर्जालिकसमस्यां दृढतया सम्मुखीकर्तुम् अद्यतनं प्राविधिकं ज्ञानं च प्राप्तुं निवेदितवान्। सबसे कठिन काम पूरे सरकारी अमले में अगर किसी सरकारी कर्मचारी का है तो पुलिस के मित्रों का है। कोरोना कालखंड में देश भर में कश्मीर से कन्याकुमारी और द्वारिका से लेकर असम तक कई सारे पुलिस के लोगों ने, हमारे अलग अलग स्तर के अधिकारियों ने, कर्मचारियों ने बहुत अच्छा काम किया। इसका अच्छा डॉक्यूमेंटेशन होना चाहिए, डॉक्यूमेंट्री भी बननी चाहिए और ये अच्छा काम क्षणजीवी नहीं होना चाहिए।
ये अच्छा काम लिंगरिंग टेस्ट में कई सालों तक समाज और देश याद रखे, इस प्रकार की व्यवस्था बीपीआरएनडी ने सब राज्यों के पुलिस बल को साथ में रखकर, सब सीएपीएफ को साथ में रखकर करनी चाहिए। अफगानिस्ताने गतेभ्यः अनेकेभ्यः दिनेभ्यः तालिबानीयानां नवप्रशासनस्य निर्माणस्य प्रयासः चलति, परम् अद्य यावत् नवप्रशासनस्य घोषणा नैव जाता। एतन्मध्ये तालिबानीयैः कृतैः गोलिकाप्रहारैः अनेके अफगानिस्तानीयाः नागरिकाः मृताः। यद्यपि तालिबानेन पञ्जशीरे अधिकारस्य घोषणा कृता, परं पञ्जशीरस्य भटैः एतद् निराकृतम्। पञ्जशीरे अधुना अपि युद्धं प्रवर्तते। अपरतः अमेरिकीयः विदेशमन्त्री ब्लिङ्कनः अद्य कतरं सम्प्राप्नोति। केन्द्रीय खेलमन्त्री अनुराग सिंह ठाकुरः टोक्यो पैरालिम्पिक् क्रीडासु रजतपदकविजेत्रा मरियप्पनेन तदीयेन च प्रशिक्षकेण राजा इत्यनेन सह मिलितवान्। एतस्मिन् अवसरे केन्द्रीय खेलमन्त्री उक्तवान् यत् मरियप्पनः राष्ट्रं गौरवान्वितं कृतवान् अस्ति। We have seen in Olympics, now in Paralympics, how Indian athletes have done extremely well. Let me congratulate Mr. Mariyappan for his outstanding performance. He has won the silver medal for India. He has done us proud in Rio as well, now in Tokyo. Let me congratulate all the Paralympians, especially Mariyappan, for being here, and congratulations. We are so proud of you. Thank you. टोक्यो पैरालिम्पिक् क्रीडा स्पर्धासु भारतस्य विजयाभियानं प्रवर्तते। बैडमिण्टन् स्पर्धायां सुहासः स्वर्णपदकाय क्रीडति। अद्य सायं पैरालिम्पिक् क्रीडा स्पर्धाः सम्पन्नाः भविष्यन्ति। समापनसमारोहे अवनिलेखरा भारतीयदलस्य ध्वजवाहिका भविष्यति। प्रियाः दर्शकाः, वैश्विक सूचना ज्ञान विज्ञान संवलितस्य वार्तावली कार्यक्रमस्य पुनः प्रसारणम् इतः परं प्रातः 7:30 भविष्यति। पार्थिनां यः स गुरुर्निगद्यते। वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। न्याये व्रजन्तु बाला यूयं हि दर्शयध्वं देशोऽयं योष्मकीनो नेतारशो हि यूयम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थिताः भविष्यामः। तावत् मङ्गलं भूयात्।